ඕ ්‍රීීමමහාගනාධිපතියනමහා ඕම් ශ්‍රීගුරුපිහොන්නමහා හරිහි ශ්‍රීසියාමලාෂ්ටෝතරසතනම ස්තෝත්‍ර. ශ්‍රීදේව්‍යවාච ජගදාහලාද ජනක විभෝමත් ප්‍රාණනායක නාම්නාමෂ්ටෝතරසතම් සම්ඥක්දේව්‍යාවදස්වමේ ईश्वर उवाच शृणुगुह्यतमं लोके साधुपृष्ठं त्वया सखे श्यामलानन्दसन्धाये नाम्नामष्टशतं प्रिये कुलसुन्दरिमत्प्राणनायिके श्यामले तव सुगोप्यमपि वक्ष्येऽहम् न हि गोप्यं तवास्ति मे अङ्गिराश्च ऋषिः प्रोक्तोऽनुष्ठुच्छन्दः प्रकीर्तितः देवता देवी सर्वविद्याप्रदायिनी मातङ्गी विजया स्यामा सुखप्रिया नीपप्रिया मदघूर्णितलोचना भक्तानुरक्ता मन्त्रे सी पुष्पिणी मन्त्रिणी शिवा त्रिकोणमध्यनिलया चारुचन्द्रावतंसिनी पूजा समालोला योनिरूपा भगेश्वरी भगप्रिया भगाराध्या सुभगा भगमालिनी रतिप्रिया चतुर्बाहुस्सुवेणी चारुहासिनी मधुप्रिया च चा जननी सर्वाणि च शिवात्मिका सिवात्मिका राजलक्ष्मीप्रदानित्या नेपोद्याननिवासिनी वीणावती कम्बुकण्ठी कामेशी यक्षरूपिणी सङ्गीतरसिकवादप्रिया नीलोत्पलद्युतिः मातङ्गतनया लक्ष्मीर्व्यापिनी विश्वरूपिणी दिव्यचन्दनदिग्दाङ्गी यावकार्द्रपदाम्बुजा कस्तूरी तिलका शुभ्रूर्बिम्बोष्टीमदलालसा विद्याराग्नि भगवती सुधापाना सुमोहिनी शङ्कताटङ्किनी गुह्या योषित्पुरुषमोहिनी किङ्करीभूतगीर्वाणी कन्यकाक्षररूपिणी स्विद्यत्कपोलफलका मुक्तारत्नविभूषिता सुनासा तनुमध्या च श्रीविद्या भुवनेश्वरी पृतुस्तनी ब्रह्मविद्या सुधासागरवासिनी गुह्यविद्यानवद्याङ्गी मन्त्रिणी रतिलोलुपा त्रैलोक्यसुन्दरी रम्या स्रग्णीकीनधारिणी आत्मैक्य सुमुखी भूता सुभगात्यन्तकारिणी कल्पोदिता कुण्डलिनी कलाधारामनस्विनी अचिन्त्यानन्तविभवा रत्नसिंहासनेश्वरी पद्मासना पद्मकरा स्वयम्भुकुसुमप्रिया कल्याणी नित्यपुष्पा च साम्भवी वरदायिनी सर्वविद्याप्रदावाच्या गुह्योपनिषदुत्तमा नृपवस्य करी भोक्त्री जगत्प्रत्यक्षसाक्षिणि ब्रह्मविष्णुसजननी सर्वसौभाग्यदायिनी गुह्याङ्गी गुह्यगोप्त्री च अमृतोद्भव, कैवल्यदात्री वसिनी सर्वसम्पत्प्रदायिनी नाम्नामष्टोत्तरशतम् श्यामलायाः प्रकीर्तितं कथितं लोकनाथेन रहस्यं सर्ववस्यदं निसायामर्थरात्रेयस्तुतिं कुर्यात्समाहितः यस्मै कस्मै न दातव्यम् इत्याज्ञाशङ्करीकृता स्वनारी योनिवत्कोप्यम् स्तोत्रं सर्वप्रयत्नतः मन्त्रहानिर्भवेत्तस्य व्यसनं महदश्नुते स्तोत्रस्य मन्त्ररूपस्य श्यामलायास्तु गोपितः इह लोके सुखी भूत्वा योगिनां प्रियः स्तुता तु सततं प्रीता स्तोतुर्लक्ष्मीप्रदा गृहे श्रीश्यामलाष्टोत्तरसतनामस्तोत्रं सम्पूर्णम् नमः शिवाय च शिवाय नमो नारायणाय